अथ पञ्चमोऽध्यायः। हरिः ओम्। नमस्ते रुद्रमन्यव उतोत इकवे नमः। बाहुभ्याम् उत ते नमः। जाते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तन्वा सन्तमया गिरिसन्ताभिशाकशिः। जामिखुङ्गिरिसन्तस्ते विवर्गस्तवे शिवाङ्गिरित्रत्रां कुरु माङ्गिगुंसीः पुरुगं जगत् शिवेन वचसा त्वगिरिसाक्ष्य वदामसि जतानः सर्वमिज्जगदयस्मत्कुसुमना असत् अद्यवोत्सदधिवक्ता प्रथमो दैव्यो विकक्क अयेष सर्वान् जम्बयत् सर्वाश्च जातु धान्यो धराचे पराशुभ असौ जस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ज्यचैनगो रुद्रा अभितो दृशुश्रिताः सहस्रशो वैकागुहेड इमये असौ जोपसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुके अथौजे अशिषत्वानो हन्तेभ्यो करन्नमः प्रमुञ्चतन्वनस्तमुभयोराक्त्युर्जाम् जाचते हस्त इकवः पराता भगवो बप विजन्दनुः कपर्दिनो विशल्यो बाणवा उन्त अनेशनसजा इकव आहुरच निगङ्गधी जाते तिर्मिदुक्तमस्ते बभूवते धनुः तयास्मान् विश्वतस्तोमयस्मया परिभुज परिते धन्वो नो हेतिरस्मान् विनक्तो विश्वतः अथौजे इगुदिष्टवारे अस्मन्निदेहितम् अवतत्य धनुष्टगुसहस्राक्ष सते खुदे निषिज्य शल्यानामुखा शिवो नः सुमना भव नमस्त आयुधाय न तताय तीक्ष्णवे उभाभ्याम् उत ते नमो बाहुभ्यां तव धन्वने मानो महान्तमुत मानो अर्वकं मान उच्यन्तमुत मान उचितम् मानो बदेः पितरं मोत मातरं मानः प्रियस्तनो रुद्ररीरिखः मानस्तोके तनयमान आयुकिमान गोकुमानो अश्वैकुरीरिकः मानो विरानुद्रभामिनो बद्रः विक्मन्तः सदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशांच पतये नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सकिञ्जराय त्विकीमते पत्तिनां पतये नमो निखङ्गिने पवितिने पुष्टानां पतये नमो बबलुषाय व्याधिने नानां पतये नमो भवस्ते जगतां पतये नमो रुद्राय ततायिने क्षत्राणां पतये नमः सुताय हन्ते वनानां पतये नमो रोहिताय स्थपतय वृक्षाणां पतये नमो भवन्तय वारिवस्कृता यौखदीनां पतये नमो मन्त्रिणे वाणिजाय चक्षाणां पतये नमः उचैर्घोषाय कन्दयते पत्तीनां पतये नमः कृष्णाय तया धावते सत्त्वानां पतये नमः सहमानाय आव्याधिनीनां पतये नमो निखङ्गिने ककुभायस्तेनानां पतये नमो निचेरवे परिसराय रण्यानां पतये नमो वंशते परिवंशते स्थायुनां पतये नमो निखङ्गिन इकुदिमते तस्कराणां पतये नमः शिखायिभ्यो जिगागुंसद्भ्यो
मुक्नतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यो विघ्नतानां पतये नमो नमः नमः नमो अग्निगिने गिरिचराय कुलुञ्चानां पतये नमो नमो युग्मद्भ्यो धन्वायेभ्यः सबो नमो नमः आत्मानेभ्यः प्रतिददानेभ्यः सबो नमो नमः आयच्छद्भ्यो शद्भ्यः सबो नमो नमो वृषिजद्भ्यो विद्यद्भ्यश्च वो नमो नमः सोपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्यो आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यो सभापतिभ्यश्च वो नमो नमो सोभ्यो सोपतिभ्यश्च वो नमो नमः आव्यादिनेभ्यो विविध्यन्तिभ्यश्च वो नमो नमः नमः ओगणाभ्यस्त्रिगुंहतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृह्येभ्यो गृह्यपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यो सेनानीभ्यश्च वो नमो नमो रथेभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यो संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तच्छद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः सोनेभ्यो मृगयुभ्यश्च वो नमः नमः सोभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्केशाय च नमः सहस्रक्षाय च शतधन्वने च नमो गिरिशयाय च शिविविष्टाय च नमो मिदुक्तमाय च कुमते च नमो रस्याय च वामनाय च नमो बृहते च बर्ह्यसे च नमो वृद्धाय च सवृद्धाय च नमो ज्ञाय च प्रथमाय च नमः आशवे चाजिराय च नमः शिग्याय च शिव्याय च नमो ऊर्माय च वसन्याय च नमो नादेयाय च द्वितीयाय च नमो ज्येष्ठ्याय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भ्याय च नमो जगन्याय च बुधन्याय च नमः सोभ्याय च प्रतिसर्ज्याय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसन्याय च नमो ऊर्वज्याय च खल्याय च नमो वन्याय च कक्षाय च नमः सर्वाय च प्रतिसर्वाय च नमः आसुखेनाय च सुरथाय च नमः सुराय च भवेदिने च नमो बिल्मिने च कवचिने च नमो बर्मिने च बरुथिने च नमः श्रुताय च सुतसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो दृक्नवे च प्रमिषाय च नमो निष्काङ्गिने च क्षुधिमते च नमस्तिच्छने कवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः सुत्याय च पथ्याय च नमः काट्याय च निप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कुप्याय च भट्ट्याय च नमो विद्याय चातप्त्याय च नमो मेघ्याय च विद्युताय च नमो बर्खाय च बर्खाय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवदाय च दुरेवदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः संभवाय च मयोभवाय च नमः शंकराय च महेश्वराय च नमः शिवाय च शिवधराय च नमः पार्ज्याय च वार्ज्याय च नमः प्रतरणाय च उत्तरणाय च नमः स्थित्याय च कुल्याय च नमः सख्याय च फेन्याय च नमः शिखत्याय च प्रवज्याय च नमः किगुशिलाय च कक्षाय च नमः कपर्दिने च विपुलस्तये च नमः इरिण्याय च प्रपत्याय च
नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गह्याय च नमः नमो हृदयाय च निवेक्याय च नमः काट्याय च गौरिष्ठाय च नमः शुक्याय च हरित्याय च नमः पाग्मुसव्याय च हृदस्याय च नमो लोप्याय च उलप्याय च नमः उर्वाय चाशुर्वाय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरमानाय च विघ्नते च नमः आकुदते च प्रखिदते च नमः इखुकृद्भ्यो धनुष्कृद्भ्यश्च वो नमो नमो वः कृगेभ्यो देवानाग्मो हृदयेभ्यो नमो विचिनत्केभ्यो नमो विचिनत्केभ्यो नमः अनिर्हतेभ्यः द्रापे अन्धसस्वते दरिद्रनीललोहित आसां प्रदानां मेकां पशूनां मावेर्मारोङ्मोत्सनः किञ्चनाममत् इमा रुद्राय तवसे कपर्दिने क्षयद्वैराय प्रवरामहे मतिः यथा समसद्वैपते चतुपते विश्वन् पुष्टं ग्राम्य अस्मन्नातुरम् जाते रुद्रशिवा तनुः शिवा विश्वाहा भेकजी शिवा ऋतस्य भेकजी तया नो मिडजीवसे परिनो रुद्रस्य ये त्रिरक्तो परित्वैखस्य दुर्मतिरगायोः अवस्थिरा मघवद्वियस्तनुखो मिडुस्तोकायतनयाय मिड मेढुक्तम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधान्यः कृतिं वसान आजरपीनाकं बिभ्रदागहि विकिरिद्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुणेतयोन्यमस्मन्निवन्तुतः सहस्राणि सहस्रशो भावस्तव एतय सासामीशानो भगवः पराचीनामुखकृधि असङ्ख्याता सहस्राणि जय रुद्र अधिभूम्यां तैकाग्निसहस्रयोजने वदन्वानि तन्मसि अस्मिन्नमहत्यर्वन्तरिक्ष भवाधि तैकाग्निसहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः शितिकण्ठा दिवग्मुरुद्रा उपस्थिताः तैकाग्निसहस्रयोजने वदन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः सर्वा अधथरा क्षमाचरा तैकाग्निसहस्रयोजने वदन्वानि तन्मसि जय वृक्षकुशकुञ्जरा नीलग्रीवा विलोहिता तैकाग्निसहस्रयोजने वदन्वानि तन्मसि जय भूतानामादिपतयो विशिखा सह कपर्दिना तैकाग्निसहस्रयोजने वदन्वानि तन्मसि जय पथां पतिरक्ष एलवृदा आयुर्युधः तैकाग्निसहस्रयोजने वदन्वानि तन्मसि जय तीर्थानि प्रचरन्ति श्रीकास्तानि कङ्गिन तैकाग्निसहस्रयोजने वदन्वानि तन्मसि जन्ये कूपि विद्यन्ति पात्रे कूपिबतो जनान् तैकाग्निसहस्रयोजने वदन्वानि तन्मसि जयन्तावन्तश्च भूयाग्निश्च दिशो रुद्रा विस्तस्तिरे तैकाग्निसहस्रयोजने वदन्वानि तन्मसि नमस्तु रुद्रेभ्यो जय देवी जय काम्बर्कमिगवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचिर दशोदीचिर दशोद्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मीडयन्तु ते जन्द्विक्मोज्यश्च नो द्वैष्टितमेखान् जम्बे दद्मः नमोऽस्तु रुद्रेभ्यो जयन्तरिक्षे जय काम्बातैकवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचिर दशोदीचिर दशोद्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मीडयन्तु ते जन्द्विघ्नोज्यस्तनो द्वष्टितमेखान् जम्बे दद्मः नमोऽस्तु रुद्रेभ्यो जय पृथिव्यां जय कामन्नभिघवः तेभ्यो दश प्राचीर दश दक्षिणा दश प्रतीचिर दशोदीचिर दशोद्वाः तेभ्यो नमो अस्तु तेनो बन्तु तेनो मीडयन्तु ते जन्द्विघ्नोज्यस्तनो द्वष्टितमेखान् जम्बे दद्मः तत्सत् रुद्रे प्रथमोऽध्यायः नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः नमः पार्वतीपतय हर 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 महादेव शम्भो।